रामायणे सुन्दरकाण्डे द्विषष्टितमः सर्गः। तान् उवाच हरिश्रेष्ठो हनुमान् वानरर्षभः। अव्यग्रमनसो यूयं मधुसेवत वानराः। अहम् आवारयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः। प्रत्युवाच प्रसन्नात्मा पिबन्धु हरयो मधु। अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया। अकार्यमपि कर्तव्यं किमङ्ग पुनरीदृशम्। अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः। साधु साध्विधि संहृष्टा वानरा प्रत्यपूजयन्। पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभं। जग्मुर्मधुवनं यत्र नदी वेगा इव द्रुतं। ते प्रविष्टा मधुवनं पालानाक्रम्य वीर्यतः। अतिसर्गाच्च पडवो दृष्ट्वा श्रुत्वा च मैथिलीं। पबुप्सर्वे मधु तदा रसवत्फलमाददुः। उत्पत्य च ततः सर्वे वनपालान् समागतान्। ताडयन्ति स्म शदशः सक्तान् मधुवने तदा। मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते। पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे। केचित् पीत्वा भविष्यन्ति मधूनि मधुपिङ्गलाः। मधुच्छिष्टेन केचिच्च जग्नुः अन्योन्यमुत्कटाः। अपरे वृक्षमूले तु शाखां गृह्य व्यवस्थिताः। अत्यर्थं च मदग्लानाः पर्णान्यास्तीर्यशेरते। उन्मत्तभूताप्लवगा मधुमत्ताश्च हृष्टवत्। क्षिपन्ति च तदान्योन्यं तलन्ति च तथा परे। केचित् प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत्। हरयो मधुना मत्ताः केचित् सुप्ता महीतले। कृत्वा किञ्चित् दसन्त्यन्ये केचित् कुर्वन्ति चेतरत्। कृत्वा किञ्चित् वदन्यन्ये केचित् बुध्यन्ति चेतरत्। येऽप्यत्र मधुपालाः स्युः प्रेष्यादतिमुखस्य तु। तेऽपि तैर्वानरैर्भीमैः प्रदिशिद्धा दिशो गताः। जानुभिस्तु प्रकृष्टाश्च देवमार्गं च दर्शिताः। अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः। हनुमता दत्तवरैः हतं मधुवनं बलात्। वयं च जानुविकृष्टा देवमार्गं च दर्शिताः। ततो दधिमुखक्रुद्धो वनपस्तत्र वानरः। हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन्। इहागच्छत गच्छामो वानरान् बलतर्पितान्। बलेन वारयिष्यामो मधुभक्षयतो वयं। श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः। पुनर्वीरा मधुवनं तेनैव सहिता ययुः। मध्ये चैषां दधिमुखः प्रगृह्य तरसा तरुं। समभ्य तावद्वेगेन ते च सर्वे प्लवङ्गमाः। ते शिलापादवां चापि पर्वतां चापि वानराः। गृहीत्वाप्यागमन् क्रुद्धा यत्र ते कपिकुञ्जराः। ते स्वामिवचनं वीरा हृदयेष्ववसज्यत। त्वरया ह्यभ्यतावन्त सालतालशिलायुधाः। वृक्षस्तां च तलस्तां च वानरान् बलदर्पितान्। अभ्यग्रामंस्ततो वीराः पालास्तत्र सहस्रशः। अत दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः। अभ्यधावन्तवेगेन हनुमत्प्रमुखास्तदा तं सवृक्षं महाबाहुम् आपदन्तं महाबलम् आर्यकं प्राहरत्तत्र बाहुभ्यां कुपितोऽङ्गदः। मदान्तश्च न वेदैनम् आर्यकोऽयं ममेदि स मदान्तश्च न वेदैनम् आर्यकोऽयं ममेति सः। अथैनं निष्पिपेषासु वेगवत् वसुधातले स भग्नबाहूरुभुजो विह्वलशोणितोषितः स भग्नबाहूरुभुजो विह्वलशोणितोषितः। मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः स समाश्वस्य सहसा संक्रुद्धो राजमातुलः। वानरान् वारयामास दण्डेन मधुमोहितान् स कथंचित् विमुक्तस्तैः वानरैर्वानरर्षभः। उवाचैकान्तमाश्रित्य भृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भर्ता नो यत्र वानरः। सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे। अमर्षीवचनं श्रुत्वा गादयिष्यन्ति वानरान् इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः। पितृपैतामहं दिव्यं देवैरपि दुरासदं स वानरानिमान् सर्वान् मधुलुब्धान् गतायुषः। घातयिष्यति दण्डेन सुग्रीवः स सुहृज्जनान् बद्याहेते दुरात्मानो नृपाज्ञा परिभाविनः। अमर्षप्रभवो रोषः सफलो नो भविष्यति एवमुक्त्वा दतिमुखो वनपालान् महाबलः। जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः। सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः। रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगदीम् आकाशान्निपपादः। सन्निपत्य महावीर्यः सर्वैस्तैः परिवारितः। हरिर्दतिमुखपालैः पालानां परमेश्वरः। स दीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रत्यपीडयत्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे द्विषष्टितमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।